जानागम सप्तथमाहुरे गजम् षडध्यमार्षयो देवजादिति देशामिष्टानि विहितानि धामशः स्थात्रे रेजन्ते विकृतानि नोपशः को नु मर्या अमीथितः सखा सखायमब्रवीत जहागो अस्मदीशते यस्तृत्या च सखिविदमं सखायम् न तस्या वाच्यपि भागो अस्ति यदीकं शृणोत्यलगद्वशृणोति हरिः ॐ स्वस्ति उपनिषद्वाक्यसेवामवधारय ॐ यतो वाचो निवर्तन्ते अप्राप्यमनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कदाचनेति तस्यैष एव शारीरः आत्मा यः पूर्वस्य तस्माद्वान्मनोऽयात् अन्योन्तर आत्मा विज्ञानमयः तेनैष पूर्णः स एष पुरुषविध एव तस्य पुरुषविधता अन्वयं पुरुषविधः तस्य श्रद्धैव शिरः ऋतं दक्षिणः पक्षः सत्योत्तरः पक्षः योगात्मा महः पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति हरिः ॐ स्वस्ति पौराणिकश्लोकसेवामवधारय मलापहारि वारि पूरभूरि मण्डितामृता वृषं प्रपातक प्रभञ्जनाति पण्डितानिशम् सुनन्दनन्दनाङ्गसङ्गरागरञ्जिता हिता धुनो दुनो मनोमलं कलिन्दनन्दिनी सदा हरिः ॐ स्वस्ति.